ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच विरूपः केतुमाच्छम्भुरम्बरीषसुतास्त्रयः विरूपात् पृषदश्वोऽभूत् तत्पुत्रस्तु रथीतरः। रथीतरस्याप्रजस्य भार्यायां तन्तवेर्थितः अंगिराजनयामास ब्रह्मवर्चस्विनः सुतान्। एते क्षेत्रे प्रसूता वै पुनस्त्वाङ्गिरसा स्मृताः रथीतराणां प्रवराः क्षत्रोपेताद्विजातयः। क्षुवतस्तु मनोर्जज्ञे इक्ष्वाकुर्घ्राणतः सुतः तस्य पुत्रशतज्येष्ठा विकुक्षिनिमिदण्डकाः। तेषां पुरस्तादभवन्नार्यावर्ते नृपा पञ्चविंशतिः पश्चाच्च त्रयो मध्ये परेण्यतः। स एकदाष्टकाश्राद्धे इक्ष्वाकुः सुतमादिशत् मांसमानीयतां मेध्यं विकुक्षे गच्छमाचिरम्। तथेति सवनं गत्वा मृगान् हत्वा क्रियार्हणान् श्रान्तो बुभुक्षितो वीरः शशञ्चाददपस्मृतिः। शेषं निवेदयामास पित्रे तेन च तद्गुरुः चोदितः प्रोक्षणायाः दुष्टमेतदकर्मकम्। ज्ञात्वा पुत्रस्य तत्कर्म गुरुणाभिहितं नृपः देशान्निस्सारयामास सुतं त्यक्तविधिं मृषा। स तु विप्रेण संवादं जापकेन समाचरन् त्यक्त्वा कलेवरं योगी स तेनावापयत्परम्। पितुर्युपरतेभ्येत्य विकुक्षिः पृथिवीमिमां शासदीजे हरिं यज्ञैः शशाद इति विश्रुतः। पुरञ्जयस्तस्य सुत इन्द्रवाह इतीरितः ककुत्स्थ इति चाप्युक्तः शृणुनामानि कर्मभिः। कृतान्त आसीत् समरो देवानां सह दानवैः पार्ष्णिग्राहो वृतो वीरो देवैर्दैत्यपराजितैः। वचनाद्देवदेवस्य विष्णोर्विश्वात्मनः प्रभोः वाहनत्वे वृतस्तस्य बभूवेन्द्रो महावृषः। स सन्नद्धो धनुर्दिव्यमादाय विशिखाञ्छितान् स्तूयमानः समारुह्य युयुत्सुः ककुदिस्थितः। तेजसाप्याजितो विष्णोः पुरुषस्य परात्मनः प्रतीच्यान् दिशि दैत्यानान्यरुणत्रिदशैः पुरम्। तैस्तस्य चाभूत् प्रधनन्तु मुलं लोमहर्षणम् यमाय भल्लैरनयद्दैत्याहन्येऽभिययुर्मृधे। तस्येषु पाताभिमुखं युगान्ताग्निमिवोल्बणम् विसृज्य दुद्रुवुर्दैत्याहन्यमानाः स्वमालयम्। जित्वा पुरन्धनं सर्वं सश्रीकं वज्रपाणये प्रत्ययच्छत्स राजर्षिरिति नामभिराहृतः। पुरञ्जयस्य पुत्रो बोधनेनास्तत्सुतः पृथुः विश्वरन्धिस्ततश्चन्द्रो युवनाश्वश्च तत्सुतः। शाबस्तस्तत्सुतो येन शाबस्तिः निर्ममे पुरे बृहदश्वस्तु शाबस्तिस्ततः कुवलयाश्वकः। यः प्रियार्थमुदङ्कस्य धुन्धुनामासुरं बली सुतानामेकविंशत्या सहस्रैरहनद्वृतः। धुन्धुमार इति ख्यातस्तत्सुतास्ते च जज्ज्वलुः धुन्धोर्मुखाग्निना सर्वे त्रयैवावशेषिताः। दृढाश्वः कपिलाश्वश्च भद्राश्व इति भारत दृढाश्वपुत्रो हर्यश्वो निकुम्भस्तत्सुतः स्मृतः। बर्हणाश्वो निकुम्भस्य कृशाश्वोऽथास्य सेनजित् युवनाश्वो भवत्तस्य सोनपत्यो वनङ्गतः। भार्याशतेन निर्विण्ण ऋषयोऽस्य कृपालवः इष्टिं स्म वर्तजाञ्चक्रुरैन्द्रीन् ते सुसमाहिताः।
राजा तद्यज्ञसदनं प्रविष्टो निशितर्षितः दृष्ट्वा शयानान् विप्रांस्तान् पपो मन्त्रजलं स्वयम् उत्थितास्ते निशाम्याथव्युदकं कलशं प्रभो पप्रच्छुक्कस्य कर्मेदं पीतं पुंसवनञ्जलम् राज्ञा पीतं विदित्वाथ ईश्वरप्रहितेन ते ईश्वराय नमश्चक्रुरहो दैवबलं बलम् ततः कालवुपावृत्ते कुक्षिन्निर्भिद्य दक्षिणम् युवनाश्वस्य तनयश्चक्रवर्ती जजानः कन्धास्यति कुमारोऽयं स्तन्यं रोरूयते भृशम् मान्धाता वत्समारोदीरितीन्द्रो देशिनीमदात् न ममारपिता तस्य विप्रदेव प्रसादतः युवनाश्वोऽथ तत्रैव तपसा सिद्धिमन्वगात् त्रसद्दस्युरितीन्द्रोऽङ्गविदधे नाम तस्य वै यस्मात्र सन्ति ह्युद्विग्नादस्य वो रावणादयः यौवनाश्वोऽथमान्धाता चक्रवर्त्यवनीं प्रभुः सप्तद्वीपवतीमेकशशासाच्युततेजसा ईजे च यज्ञं क्रतुभिरात्मविद्भूरि दक्षिणैः सर्वदेवमयं देवं सर्वात्मकमतीन्द्रियम् द्रव्यं मन्त्रो विधिर्यज्ञो यजमानस्तथर्त्विजः धर्मो देशश्च कालश्च सर्वमेतद्यदात्मकम् यावत् सूर्यमुदेति स्म यावच्च प्रतितिष्ठति सर्वं तद्यौवनाश्वस्य मान्धातुः क्षेत्रमुच्यते शशबिन्दोर्दुहितरिबिन्दुमत्यामधान् पुरुकुत्समम्बरीशं मुचुकुन्दं च योगिनम् तेषां स्वसारः 50 सौभरिं वौरिरेपतिम् यमुनान्तर्जले मग्नस्तप्यमानः परन्तपः निर्वृतिं मीनराजस्य वीक्ष्य मैथुनधर्मिणः जातस्पृहो नृपं विप्रः कन्यामेकामयाचता सोऽप्याह गृह्यतां ब्रह्मन् कामं कन्या स्वयंवरे स विचिन्त्याप्रियं स्त्रीणां जरठोऽयमसम्मतः वलीपलितये जत्कयित्यहं प्रत्युदाहृतः साधयिष्ये तथात्मानं सुरस्त्रीणामपीप्सितं किं पुनर्मनुजेन्द्राणामिति व्यवसितः प्रभुः मुनिः प्रवेशितः क्षत्रा कन्यान्तः पुरमृद्धिमत् वृतश्च राजकन्याभिरेकः 50 तासां कलिरभूद्भूयांस्तदर्थे पोह्य सौहृदम् ममानुरूपो नायं व इति तद्गतचेतसाम् स बह्वृतस्ताभिरपारणीयतपश्रियानर्घ्यपरिच्छदेषु गृहेषु नानोपवनामलाम्भः सरस्सु सौगन्धिककाननेषु महार्हशय्यासनवस्त्रभूषणस्नानानुलेपाभ्यवहारमाल्यकैः स्वलङ्कृतस्त्रीपुरुषेषु नित्यदारे मेनुगायद्विजभृङ्गवन्दिषु यद्गार्हस्थ्यन्तु संवीक्ष्य सप्तद्वीपवतीपतिः विस्मितस्तम्भमजहात् सार्वभौमश्रियान्वितम् एवं गृहेष्वभिरतो विषयान् विविधैः सुखैः सेवमानो न चातुष्यदाज्यस्तोकैरिवानलः स कदाचिदुपासेन आत्मावह्नवमात्मनः ददर्श बह्वृचाचार्यो मीनसङ्गसमुत्थितम् अहो इमं पश्यत मे विनाशं तपस्विनः सच्चरितौ रतस्य अन्तर्जले वारिचरप्रसङ्गात् प्रत्यावितं ब्रह्मचिरं धृतं यत् सङ्गं त्यजेत मिथुनव्रतिनां मुमुक्षुः सर्वात्मना न विसृजेद्बहिरिन्द्रियाणि एकश्चरन् रहसि चित्तमनन्त ईशे युञ्जीत तद्व्रतिषु साधुषु चेत्प्रसङ्गः एकस्तपस्व्यहमथाम्भसि मत्स्यसङ्गात् 50 समुत 5 सहस्रसर्गः
नान्तं व्रजां युभयकृत्यमनोरथानां मायागुणैर्हृतमतिर्विषयेऽर्थभावः एवं वसन् गृहे कालं विरक्तो न्यासमास्थितः वनं जगामानुययुस्तत्पत्न्यः पतिदेवताः तत्र तप्त्वा तपस्तीक्ष्णमात्मकर्षणमात्मवान् सहैवाग्निभिरात्मानं युजोज परमात्मनि तास्वपत्युर्महाराज निरीक्ष्याध्यात्मिकीं गतिम् अन्वेयुस्तत्प्रभावेण अग्निं शान्तमिवार्चिषः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सौभर्याख्याने षष्ठोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।